नमस्कार बंधुगण, आपणको आम चैनल को स्वागत। आमर लक्ष्य आपणक जीवन को मंत्र गुड़िकर अलौकिक शक्ति द्वारा सुख और समृद्धि रे भरीदेवा। तेणु आमर एही चैनल को सब्सक्राइब करी बेल आइकन को प्रेस कर दियंतु, जहा द्वारा आपण प्रतिदिन नुआ नुआ शक्तिशाली और दिव्य मंत्रर वीडियो पाई परिबे, जहा आपणको और आपणक परिवार को नकारात्मक शक्ति गुड़िकर रक्षा करी आपणको एक शांतिपूर्ण और सफल जीवन प्रदान करिब। तेबे आसंतु सुनिबा सेहीपरि एक अलौकिक मंत्र। वीडियोटी भल लागिले लाइक करी कमेंट बॉक्स रे आपणक आराध्य देवी और देवतांक नाम लिखि दियंतु। अतुलित बलधामं हेमशूलाभदेहं दनुजवन कृशानं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपति प्रिय भक्तं पातजातं नमामि। अतुलित बलधामं हेमशूलाभदेहं दनुजवन कृशानं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपति प्रिय भक्तं पातजातं नमामि। अतुलित बलधामं हेमशूलाभदेहं दनुजवन कृशानं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपति प्रिय भक्तं पातजातं नमामि। अतुलित बलधामं हेमशूलाभदेहं दनुजवन कृशानं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपति प्रिय भक्तं पातजातं नमामि। अतुलित बलधामं हेमशूलाभदेहं दनुजवन कृशानं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपति प्रिय भक्तं पातजातं नमामि। अतुलित बलधामं हेमशूलाभदेहं दनुजवन कृशानं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपति प्रिय भक्तं पातजातं नमामि। अतुलित बलधामं
हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं
रघुपति प्रिय भक्तं पातजातं नमामि। अतुलित बलधामं हेमशूलाभदेहं दनुजवन कृशानं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपति प्रिय भक्तं पातजातं नमामि। अतुलित बलधामं हेमशूलाभदेहं दनुजवन कृशानं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपति प्रिय भक्तं पातजातं नमामि। अतुलित बलधामं हेमशूलाभदेहं दनुजवन कृशानं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपति प्रिय भक्तं पातजातं नमामि। अतुलित बलधामं हेमशूलाभदेहं दनुजवन कृशानं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपति प्रिय भक्तं पातजातं नमामि। अतुलित बलधामं हेमशूलाभदेहं दनुजवन कृशानं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपति प्रिय भक्तं पातजातं नमामि। अतुलित बलधामं हेमशूलाभदेहं दनुजवन कृशानं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपति प्रिय भक्तं पातजातं नमामि। अतुलित बलधामं हेमशूलाभदेहं दनुजवन कृशानं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपति प्रिय भक्तं पातजातं नमामि। अतुलित बलधामं हेमशूलाभदेहं
दनुजवनकृशानु ज्ञानिनामग्रगण्यम् सकलगुणनिधानम् वानराणामधीशम् रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानु ज्ञानिनामग्रगण्यम् सकलगुणनिधानम् वानराणामधीशम् रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानु ज्ञानिनामग्रगण्यम् सकलगुणनिधानम् वानराणामधीशम् रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानु ज्ञानिनामग्रगण्यम् सकलगुणनिधानम् वानराणामधीशम् रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानु ज्ञानिनामग्रगण्यम् सकलगुणनिधानम् वानराणामधीशम् रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानु ज्ञानिनामग्रगण्यम् सकलगुणनिधानम् वानराणामधीशम् रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानु ज्ञानिनामग्रगण्यम् सकलगुणनिधानम् वानराणामधीशम् रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानु ज्ञानिनामग्रगण्यम् सकलगुणनिधानम् वानराणामधीशम्
रघुपतिप्रिय भक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रिय भक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रिय भक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रिय भक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रिय भक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रिय भक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रिय भक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रिय भक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं
दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं
रघुपति प्रिय भक्तं पातजातं नमामि। अतुलित बलधामं हेमशूलाभदेहं दनुजवन कृशानं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपति प्रिय भक्तं पातजातं नमामि। अतुलित बलधामं हेमशूलाभदेहं दनुजवन कृशानं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपति प्रिय भक्तं पातजातं नमामि। अतुलित बलधामं हेमशूलाभदेहं दनुजवन कृशानं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपति प्रिय भक्तं पातजातं नमामि। अतुलित बलधामं हेमशूलाभदेहं दनुजवन कृशानं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपति प्रिय भक्तं पातजातं नमामि। अतुलित बलधामं हेमशूलाभदेहं दनुजवन कृशानं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपति प्रिय भक्तं पातजातं नमामि। अतुलित बलधामं हेमशूलाभदेहं दनुजवन कृशानं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपति प्रिय भक्तं पातजातं नमामि। अतुलित बलधामं हेमशूलाभदेहं दनुजवन कृशानं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपति प्रिय भक्तं पातजातं नमामि। अतुलित बलधामं हेमशूलाभदेहं
दनुजवनकृशानुं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं
रघुपतिप्रिय भक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रिय भक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रिय भक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रिय भक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रिय भक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रिय भक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रिय भक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रिय भक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं
दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं
रघुपति प्रिय भक्तं पातजातं नमामि। अतुलित बलधामं हेमशूलाभदेहं दनुजवन कृशानं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपति प्रिय भक्तं पातजातं नमामि। अतुलित बलधामं हेमशूलाभदेहं दनुजवन कृशानं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपति प्रिय भक्तं पातजातं नमामि। अतुलित बलधामं हेमशूलाभदेहं दनुजवन कृशानं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपति प्रिय भक्तं पातजातं नमामि। अतुलित बलधामं हेमशूलाभदेहं दनुजवन कृशानं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपति प्रिय भक्तं पातजातं नमामि। अतुलित बलधामं हेमशूलाभदेहं दनुजवन कृशानं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपति प्रिय भक्तं पातजातं नमामि। अतुलित बलधामं हेमशूलाभदेहं दनुजवन कृशानं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपति प्रिय भक्तं पातजातं नमामि। अतुलित बलधामं हेमशूलाभदेहं दनुजवन कृशानं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपति प्रिय भक्तं पातजातं नमामि। अतुलित बलधामं हेमशूलाभदेहं
दनुजवनकृशानुं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं
रघुपतिप्रिय भक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रिय भक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रिय भक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रिय भक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रिय भक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रिय भक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रिय भक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रिय भक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं
दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं
रघुपतिप्रिय भक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रिय भक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रिय भक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रिय भक्तं पातजातं नमामि। अतुलितबलधामं हेमशूलाभदेहं दनुजवनकृशानुं ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रिय भक्तं पातजातं